नमो भगवते वासुदेवाय ॐ श्रीकृष्णपरमात्मने नमः कदाचित् कोपालान् विहितमखसंहारविभवान् निरीक्ष त्वं शौरे मघव मदमुं सितुमन विजानन्यप्येदान् विनयमृदुनन्दादिपशुवान् अभृक्षस्खो वायं जनकभवदामुद्यमैरी बभाषे नन्दस्त्वां सुत ननुविधेयो मघवदो मघो वर्षे वर्षे सुखयदि स वर्षेण पृथिवीं तृणां वर्षायुक्तं निखिलमुपजीव्यं महिदले विशेषादस्माकं तृणसलिलजीव्या हि पशव इति श्रुत्वा वाजं विदुरै भवानाह सरसं धिगेदन्नो सत्यं मघव जनिता अदृष्टम् जीवानां सृजदि खजुवृष्टिम् समुदि महारण्ये वृक्ष किमिव बलिमिन्द्राय दददे इदम् तावत् सत्यम् यदि ह पशवो नः कुलधनुम् तदा जीव्याय सुरेभ्यो समुदिता सुरेभ्योऽप्युत्कृष्टादनुधरणि देवाक्षिदिदले തദസ്തേപരാധ്യയി ജഗതിരജനം ശ്രോയ് ബഹു മതിയുദസ്തത്തെ പശുവാ ദ്ർച്ചോ ബലി മദഗരുചക്ഷിതി വൃധേ വിധുപ്രദക്ഷിണ്യം സുപൃശമനമന്മാർ ശൈലാത്മാലിമിളമാരപുര अवोधच्छैवम् तङ्गिमिह विदधं मे निगदितम् गिरीन्द्रोऽनन्वेष स्वबेरिमुपभुङ्े स्वपुष अयम् गोत्रो गोत्र द्विषिज कुभिरे इत्युक्त समस्ता इत्युक्ता जगुषुरखिला गोगुलजुषा परिप्रेदायादा खलु भवतु वेदा व्रजजुषो प्रजम् यावत्तावन् निजमथविभङ्गम् निशमयन् भवन्तम् जानाप्यन्यधिग रजसाक्रान्तहृदयो न सेखे देवेन्द्रस्तु तु वरचिदात्मो नदिरवि मनुष्यत्वं यादो मधु अभिदेवेश विनयम् विधत्ते महिमा तदच्छ ध्वं शिष्ये पशुवहतभस्य श्रियमिति प्रवृत्तस्त्वाञ्जेतुम् स मघवा दुर्मदनिधि त्वदा प्रलय जलदानं प्रलयजलदानम्बरभुवि